सर्वभूते शिवाय सततं नमः नमः प्रकृते भद्राय नियता प्रणदास्मदा नमो नित्याय गौरी धात्रे नमो नमः ज्योत्स्नाय चेन्द्ररूपिणे सुखाय सत्वं नमः कल्याणे प्रणदा बुद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये भूभृता लक्ष्मी शर्माण्ये ते नमो नमः महाव्याधिरोद्राय दास्तस्यै नमो नमः नमो प्रतिष्ठाय देवने कृते नमो नमः या देवी सर्वभूतेषु चेतनेत्य विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मात्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधिष्ठात्री भूतानां चाख्यतेषु च भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः नमस्तस्यै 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 नमो नमः